कथानो नंकाद प्रिय पिता पुत्रन हस्तायो दधित्वे वृत्त परिहिषः क्वानो नंकत्व अर्थंगंता दिवो न पृथिव्याः क्वावो गावो नरन्यन्ति क्वावस्सुम् नानव्याम् श्रीमरोदक्वासु पिता क्वो वो विश्वानि सौभागम् यद्योऽयम् पृष्टिमातरो मर्ता सस्यातानाम् स्तोतावो अमृतः स्यात् मा वो मृगो न यवासे चरित भूतजोष्यः पधायमस्य गादुप मोषणः परापर निरोधिर्ग्रहणावदीत् पदेष्टदृष्टाय सह सत्यं त्वेषामवन्तो धन्वञ्चिद ऋत्रिया सह विहङ्गृण्वन्त्यवाताम् वाश्रेव विद्युन्मेमाधिवत्सन्न माता श्रीशक्ति यदेषाम् वृष्टिरसज्जी दिवा चित्तमः कृण्वन्ति पद्यन्येनोदबाहेन यत्रोधिवीम् व्युन्दन्ति अधस्वनान् मरुतम् विश्वमासत्तपार्थिवम् अरेरन्तप्रमानुषाः मरुतो वेणुपाणिभश्चित्र रोदस्वतीर्णो याते मघित्रयामभिः श्रावस्वन्तु नेमयो रथा अश्वास एषाम् सुसंस्कृता अभिशावः अच्छावदातना गिराजराजै ब्रह्मणस्पतिम् अग्निम् मित्रम् न दर्शतम् मिमेः श्लोकामास्ये पर्जन्य इव ततनः गाया गायत्र मुख्यम् वन्दस्वमारुदम् गणम् त्वेषम् प्रणस्युमर्किणम् अस्मे वृद्धा आसन्निह शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।